ஸ்ரீமன் நாராயணீயம் தசகம் 15 கபில உபதேசக கபிலரின் அறிவுரை கபிலரின் உபதேசம். ஸ்ரீ ஹரயே நமக. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. மதிரிஹ குணசக்தா பந்தகிருத்தேஷ்வசக்தா தூ அமிர்தகிருது பருந்தே பக்தியோகஸ்து சக்திம் மகதனுகமலப்யா பக்திரேவாத்ர சாத்யா கபிலதனுரிதித்வம் தேவஹூத்யை ன்யகாதீஹி பிரகிருதிமகதஹங்காராಶ್ಚ மாத்ராಶ್ಚ பூதானி अपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदित विभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीहि प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वा लोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीहि विमलमतिरुपातैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीहि मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोग प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीहि अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशति हि गृहसक्तो यातनामय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीहि युवति जठरकिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत् एव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीहि पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्म तूदक्पतार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीहि इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगि सङ्गैः विमलमतिरतासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पदाम्बोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूय मयान्मे गुरुपवनपुरेश त्वय्युपादत्स्व भक्तिं। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।